ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 9 श्लोका 8। लभस्व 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 भुवनत्रयी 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 लभस्व भुवनत्रयी लभस्व भुवनत्रयी लभस्व भुवनत्रयी रचन दक्षतां रचन दक्षतां रचन दक्षताम् अक्षताम् अक्षताम् अक्षतां रचन दक्षताम् अक्षतां रचन दक्षताम् अक्षतां रचन दक्षताम् अक्षतां रचन दक्षतामक्षतां रचन दक्षतामक्षतां रचन दक्षतामक्षतां लभस्व भुवनत्रयी लभस्व भुवनत्रयी लभस्व भुवनत्रयी रचन दक्षतामक्षतां रचन दक्षतामक्षतां रचन दक्षतामक्षतां लभस्व भुवनत्रयी रचन दक्षतामक्षतां लभस्व भुवनत्रयी रचन दक्षतामक्षतां लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण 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 मत् अनुग्रहं मत् अनुग्रहं मत् अनुग्रहं मदनुग्रहं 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 गृहाण मदनुग्रहं गृहाण मदनुग्रहं गृहाण मदनुग्रहं कुरु तपश्च कुरु तपश्च कुरु तपश्च भूयः विधे भूयः विधे भूयः विधे भूयो विधे भूयो विधे भूयो विधे कुरु तपश्च कुरु तपश्च कुरु तपश्च भूयो विधे भूयो विधे भूयो विधे कुरु तपश्च भूयो विधे कुरु तपश्च भूयो विधे कुरु तपश्च भूयो विधे गृहाण मदनुग्रहं गृहाण मदनुग्रहं गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे कुरु तपश्च भूयो विधे कुरु तपश्च भूयो विधे गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवतु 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 अखिल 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 भवतु अखिल भवतु अखिल भवतु अखिल भवत्वखिल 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 साधनी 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 भवत्वखिल साधनी भवत्वखिल साधनी भवत्वखिल साधनी मयि च मयि च मयि च भक्तिः अति उत्कटा भक्तिः अति उत्कटा भक्तिः अति उत्कटा भक्तिरत्युत्कटा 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 इति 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 भक्तिरत्युत्कटा इति भक्तिरत्युत्कटा इति भक्तिरत्युत्कटा इति भक्तिरत्युत्कटेति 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 मयि च भक्तिरत्युत्कटेति मयि च भक्तिरत्युत्कटेति मयि च भक्तिरत्युत्कटेति भवत्वखिलसाधनी भवत्वखिलसाधनी भवत्वखिलसाधनी। मयि च भक्तिरत्युत्कटेति। मयि च भक्तिरत्युत्कटेति। मयि च भक्तिरत्युत्कटेति। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरम् उदीर्य गिरम् उदीर्य गिरम् आदधा आदधा आदधा। उदीर्य गिरमादधा उदीर्य गिरमादधा उदीर्य गिरमादधा। मुदित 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 चेतसं चेतसं चेतसं। मुदितचेतसं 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 वेधसं वेधसं वेधसं। मुदितचेतसं वेधसं मुदितचेतसं वेधसं मुदितचेतसं वेधसं। उदीर्य गिरमादधा उदीर्य गिरमादधा उदीर्य गिरमादधा। मुदितचेतसं वेधसं मुदितचेतसं वेधसं मुदितचेतसं वेधसं। उदीर्य गिरमादधा मुदितचेतसं वेधसं। उदीर्य गिरमादधा मुदितचेतसं वेधसं। उदीर्य गिरमादधा मुदितचेतसं वेधसं। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदिचेतसं वेधसं। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति। उदीर्य गिरमादधा मुदितचेतसं वेधसं। लभस्व भुवनत्रयी रचनदक्षतामक्षतां। गृहाण मदनुग्रहं गुरुतपश्च भूयो विधे। भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटेति उदीर्य गिरमादधा मुदितचेतसं वेधसम्।